वेदान्ताः परिनिष्पन्नं परं ब्रह्म तदुपासनं च अपरिमित फलं बोधयन्ति इति तन्निर्णयफलः ब्रह्मविचारः कर्तव्यः इत्युक्तम्। अत्र आचार्यैः न्यायपरिशुद्धौ तत्त्वमुक्ताकलापे च अन्यापि काचित् प्रक्रिया उक्ता। भाष्ये तु स्थलद्वयमेव उक्तम्, प्रकारान्तरेणापि इति द्वितीयं स्थलमेव उक्तम्। तत्र मन्ये कार्यार्थत्वेपि वेदस्य ब्रह्मविचारः कर्तव्यः एव। वेदः कार्यार्थश्चेदपि ब्रह्मविचारः कर्तव्यः एव। कथम्? आत्मा वा अरे द्रष्टव्यः, श्रोतव्यो, मन्तव्यो, निध्यातव्यः, सोन्वेष्टव्यः, सन्जिज्ञास्तव्यः, विज्ञाय प्रज्ञां कुर्वीत, नहरोऽस्मिन् अन्तराकाशः तस्मिन्नेदं तदन्वेष्टव्यं, तद्वा विजिज्ञास्तव्यं, तत्रापि दशरं गगनं विशोकः तस्मिन्नेदं तदुपासितव्यम् इत्यादिभिः प्रतिपन्न उपासनविषय कार्याधिकृतफलत्वेन ब्रह्मविदाप्नोति फलम् इत्यादिभिः ब्रह्मप्राप्तिः श्रूयते इति। तत्र एवम् उच्यते, ब्रह्मसिद्धं वस्तु वेदः सर्वोऽपि कार्यार्थ एव इति मया निर्बन्धः क्रियते। तथा सति सिद्ध ब्रह्मबोधक वेदान्तानां कथं प्रामाण्यं? यथा सिद्धे व्युत्पत्तिर्नास्ति, सिद्धे व्युत्पत्तिर्नास्ति चेत् अनन्तरमपि केवलसिद्ध परवाक्यानां बोधकत्वं नास्ति इति सुरप्रकाशिकायाम् उक्तं। तद् भवद्भिः स्मर्तव्यम्, उपजीव्य विरोधः भविष्यति। व्युत्पत्तिकाले कार्यान्विते एव व्युत्पत्तिः इति यदि भवति तर्हि तदनन्तरमपि कार्यवाचकपद असमभिव्याहारे व्युत्पत्तिः न भवति। कार्यवाचकपद असमभिव्याहारे शाब्दबोधः न भवति, शब्दबोधः न भवति इति तेषाम् आशयः। यदि सः आशयः तत्र स्वीक्रियते तदानीं भाष्यकारः वदति तदानीमपि चिन्ता नास्ति। कथम् इत्येत् ब्रह्म सिद्धं वस्तु इत्युच्यते, ब्रह्मापि कार्यान्वितमेव। आत्मा वा अरे द्रष्टव्यः, श्रोतव्यो, मन्तव्यः। तत्र तु दर्शनसमानाकारं ध्यानं विधीयते। सोन्वेष्टव्यः, स विजिज्ञास्तव्यः, विज्ञाय प्रज्ञां कुर्वीत, दहरोऽस्मिन् अन्तराकाशः तस्मिन् तदन्वेष्टव्यं, तद्वा विजिज्ञासितव्यं, तत्रापि जठरं गगनं विशोकः तस्मिन् तदुपासितव्यम् इत्यादिभिः प्रतिपन्न उपासनविषय कार्याधिकृतफलत्वेन इत्यादिभिः प्रतिपन्नं यद् उपासनम्, उपासनविषयकार्यम्, उपासनविषयकार्यम् चेत् कार्यम् इत्यत्र कृतिसाध्यम् अर्थः। कृतेः सविषयकत्वात् कृतिविषयभूतं कार्यमपि सविषयकं, याचितमण्डलन्यायः इति उच्यते। इयम् एका रीतिः। तत्चिन्तामोद अन्या रीतिः उक्ता। विषयत्वं नाम व्यावर्तकत्वं, कार्यस्य यागविषयकत्वं नाम यागजन्यत्वम् इत्युक्तम्। अन्ये केचित् एवं वदन्ति, यागस्य नियोगरूपत्वात्, नियोगस्य सविषयकत्वात् यागविषयकत्वं नियोगस्य इति वदन्ति। कथमपि भवतु, उपासनविषयकार्यं नाम उपासनविषयकं यत् कार्यं तस्य कार्याधिकृतं किं भवति? कार्याधिकृतफलत्वेन कार्याधिकृतः पुरुषः, अस्मिन् कार्ये अधिकृतः कश्चित् पुरुषः, तस्य पुरुषस्य किं फलं? ब्रह्मविदाप्नोति परम् इत्यादि ब्रह्मप्राप्तिः श्रूयते। एवञ्च सर्वम् आगतम् अस्माकं। नियोज्यः कः? नियोज्यः कः? ब्रह्मवित्। अथवा तत्र ब्रह्मप्राप्तिकामना वा, ब्रह्मप्राप्तिं यः कामयते सः नियोज्यः। ब्रह्मप्राप्तिफलं नियोज्य विशेषणं ब्रह्मप्राप्तिः
ब्रह्मप्राप्ति कामनाभाव नियोज्य विशेषणम्। एवञ्च कार्यम् इत्युक्तौ एकं किञ्चित् वस्तु नास्ति, तस्य बहूनि वस्तूनि अपेक्षितानि। नियोज्य अपेक्षितः, नियोज्य विशेषणम् अपेक्षितं, विषयः अपेक्षितः, एतत् सर्वम् अपेक्षितं किल, तत्सर्वम् अत्र अस्ति इति वदति। उपासनविषयकार्यम् इति कथनेन तत्र कार्यविषयः लब्धः, नियोज्यविशेषणमपि लब्धं, फलं लब्धम्। एवञ्च विधिशेषत्वेन ब्रह्म प्रतिपाद्यते इति कृत्वा कार्यान्विततया ब्रह्म प्रतिपादनं वर्तते इति कृत्वा कार्यार्थत्वेपि वेदस्य वेदान्तवाक्यानाम् अप्रामाण्यं नास्ति। वेदान्तवाक्यानि सर्वाण्यपि कार्यबोधक विधिशेषभूतानि इति कृत्वा कार्यबोधक विधि शेषभूतानि इति कृत्वा सर्वेषां तावत् कार्यबोधक वाक्य शेषभूतानि भवन्ति। ब्रह्म तावत् वेदान्तवाक्येषु यानि विधिवाक्यानि भवन्ति तत्र कार्यान्विततया बोधितं वर्तते। यत्र ब्रह्म कार्यान्विततया न बोधितं वेदान्तवाक्ये एव अन्यत्र तान्यपि वेदान्तवाक्यानि तादृशानि वेदान्तवाक्यान्यपि प्रमाणान्येव शेषभावम् अनुभवन्ति इति। तत्र उदाहरणम् उच्यते, ब्रह्मस्वरूप तद्विशेषणानां कार्य उपयोगितया एव सिद्धेः। सिद्धिः ब्रह्मस्वरूप तद्विशेषणानां कार्य उपयोगितया भवति। सिद्धेः इति पङ्क्तिरस्ति, कार्य उपयोगितयैव सिद्धेः इति। कार्य उपयोगित्वेनैव सिद्धिः वर्तते इति। कार्योपयोगित्वेन सिद्धिः ब्रह्मणः भवति, तद्विशेषणानां भवति, उपासनस्य भवति। एवं सर्वेषामपि कार्योपयोगित्वेन सिद्धिर्भवति। एवं ब्रह्मप्राप्तेरपि भवति। तत्र केचन दृष्टान्ताः उक्ताः। दुःख असंभिन्न देशविशेष रूपस्वर्गादिवत् यन्न दुःखेन संभिन्नं न च ग्रस्तम् अनन्तरम् इति वाक्यमस्ति। तत्र उक्तस्वर्गः भवता स्वीक्रियते वा न वा? यजेत स्वर्गकामः इत्यत्र यः स्वर्गः विधिशेषत्वेन प्रतिपादितः तस्य स्वरूपं यन्न दुःखेन संभिन्नम् इति श्रुतिवाक्येन प्रतिपन्नम्। अस्य वाक्यस्य प्रामाण्यं स्वीक्रियते वा न वा? अस्य वाक्यस्य प्रामाण्यं स्वीक्रियते। कुतः? कार्ये साक्षात् अन्वितः यः स्वर्गः तस्य स्वरूपम् अनेन बोध्यते, अनेन अर्थवादेन बोध्यते। तथैव रात्रिसत्र प्रतिष्ठावः प्रतिष्ठन्ति हवा ये एता रात्रि उपयन्ति इति श्रुतिः। तत्र प्रतिष्ठाकामः उपेया इति वचनं नास्ति। प्रतिष्ठाकामः उपेयादिति वचनं नास्ति। तथा वचनस्य अभावेपि रात्रिसत्रे प्रतिष्ठा फलं लभ्यते अर्थवादेन। अर्थवादोक्त प्रतिष्ठाख्यं फलं रात्रिसत्र ज्योतिर्गौरायुर्त्रयः भवन्ति यं वावत् ज्योतिरन्तरिक्षं गौरसावायुरेष्वेव लोकेषु प्रतिष्ठन्ति इति रात्रिसत्रविधायकवाक्यं। तद्वाक्ये इदं वाक्यम् अन्वेति, एकवाक्यतया अन्वेति अर्थवादवाक्यं। तत्सर्वं तु मीमांसायाम् उक्तमेव, वाक्यैकवाक्यता वा पदैकवाक्यता वा इति विचारः तत्र कृतः वर्तते। रात्रिसत्र प्रतिष्ठावत् अपगोरण शतयातना साध्यसाधनभाववच्च
यो ब्राह्मणाय अपगुरेत् तं शतेन यातयात् यातयेति अस्ति यातयात् इति श्रुतिः। ब्राह्मणाय यः अपगोरणं करोति अपगुरुते अपगुरुते नाम कोऽर्थः इत्युक्तौ निन्दां करोति। निन्दा क्रियते चेत् तस्य किं भवति यमः शतदण्डेन तं पीडयति इत्यस्ति। तस्य शतयातनाः भवन्ति इति हेतुमतोः लिङ् इति सूत्रमत्र विवक्षितं। तत्र पश्यतु तत्रापि साध्यसाधनभावः तत्र विष्यते किल। साक्षात् विधिवाक्ये साध्यसाधनभावः उक्तो वा? यः तत्र एवं भवति यः इति मास्तु ब्राह्मण अपगोरणा शतयातना साधनम् इति वाक्यमस्ति। तथा नास्ति। तथापि तत्र स्वीक्रियते वा न स्वीक्रियते किल। गामानये इत्यादिष्वपि वाक्येषु न कार्यार्थे व्युत्पत्तिः। अत्र पश्यन्तु दृष्टान्ते दाष्टान्तिके च सर्वत्र कार्य उपयोगित्वेन सिद्धत्वं समानम्। एवञ्च ब्रह्म तद्विशेषणानां फलस्य च कार्य उपयोगित्वेनैव सिद्धत्वात् कार्यपरत्वे स्वीकृते अपि न दोषः। परन्तु नायं सिद्धान्तः अन्वारुह्योक्ति दैन्यं न हि सह तरुजुः सूत्रकृत् वावधूतः इति अधिकरणसारवण्याम् उक्तम्। सामानये इत्यादिष्वपि वाक्येषु न कार्यार्थे व्युत्पत्तिः। सामानय इत्यादि वाक्येष्वपि कार्यार्थे व्युत्पत्तिर्नास्ति। तेन उक्तं किल पूर्वपक्षः। कुतः? भवदभिमतकार्यस्य दुर्निरूपत्वात्। प्राभाकरेण कार्यं इति उच्यते। भगवतः कार्यपदार्थः विशोध्य खण्ड्यते। इतः परं किं कृतिभावभावि कृत्युद्देश्यं हि भवतः कार्यं। किमुक्तं? कृतिसाध्यं प्रधानं यत् तत्कार्यम् अभिधीयते इति प्रकरणपञ्चिका। कृतिसाध्यं प्रधानं यत् तत्कार्यम् अभिधीयते इति। अतः कृतिसाध्यत्वे सति प्रधानत्वं कार्यत्वं। कृतिसाध्यत्वं पाकादोऽपि अस्ति परन्तु उद्देश्यत्वं नास्ति। कृत्युद्देश्यत्वम् इष्टेप्यस्ति। इष्टत्वं कृत्युत्र एवं वर्तते। किञ्चित् सावधानं द्रष्टव्यं। कृतिसाध्यत्वे सति प्रधानत्वं कार्यत्वम् इति प्रकरणपञ्चिकायाम् उक्तम्। श्रुतप्रकाशिकाचार्यैः किम् उक्तं? कृतिसाध्यत्वे सति इष्टत्वे सति कृत्युद्देश्यत्वम् इति। इष्टत्वं फलेपि भवति। तद्वारणार्थं कृतिप्रधानत्वम् इत्युक्ते पश्यन्तु। इष्टत्वं कृतिसाध्यत्वं च यद्युच्यते इष्टत्वं तावत् फले वर्तते। इष्टत्वं फले वर्तते। कृतिसाध्यत्वं तावत् भावे वर्तते। भावे नाम धात्वर्थे वर्तते। कृतिप्रधानत्वं तावत् उभयत्र नास्ति। एवं वक्तव्यम्। इष्टत्वं फलेपि वर्तते। कृतिसाध्यत्वं भावे धात्वर्थेपि वर्तते। उद्देश्यत्वं तावत् अपूर्वे एव वर्तते इति तेषाम् अभिप्रायः। अत्र प्रश्नः भवति कृतिसाध्यत्वे सति कृत्युद्देश्यत्वम् इत्येव उच्यते।
कृतिसाध्यत्वमात्र उक्तम् पाके अतिव्याप्तिः अतः कृत्युद्देश्यत्वम् इति कृत्युद्देश्यत्वम् इत्येव उच्यते कृत्युद्देश्यत्वम् इत्येव उच्यते तर्हि तत्र पाके नातिव्याप्तिः किल इति चेत् कृत्युद्देश्यत्वम् इत्यस्य वर्णनं क्रियते कृत्युद्देश्यत्वं नाम कृत्य आप्तुम् इष्टं फलमपि तथा भवति अतः कृत्युद्देश्यत्वमात्रं फले अतिव्याप्तं कृतिसाध्यत्वमात्रं यागे अतिव्याप्तं फले धात्वर्थे अतिव्याप्तं ततः किं कर्तव्यं कृत्युद्देश्यत्वस्य कृतिसाध्यत्वम् इत्युक्तम् यागे कृतिसाध्यत्वं नास्ति यागे कृतिसाध्यत्वम् अस्ति कृत्युद्देश्यत्वं नास्ति फले कृत्युद्देश्यत्वम् अस्ति कृतिसाध्यत्वं नास्ति इत्येव वक्तव्यं परन्तु श्रुतप्रकाशिकाचार्यैः किम् उक्तं कृतिसाध्यत्वम् इष्टत्वं कृतिप्रधानत्वम् इति त्रयः अंशाः उक्ताः तत्र कृत्युद्देश्यत्वं द्विधा विभक्तं कृत्युद्देश्यत्वं नाम इष्टत्वे सति कृतिप्रधानत्वम् इष्टत्वे सति कृतिप्रधानत्वम् एवञ्च इदानीं दलप्रयोजनं वक्तव्यम् इष्टत्वमात्र उक्तौ फले अतिव्याप्तिः कृतिसाध्यत्वे सति इष्टत्वम् इत्युक्तौ फले नातिव्याप्तिः कृतिसाध्यत्वमात्र उक्तौ धात्वर्थे अतिव्याप्तिः अतः इष्टत्वम् इत्युक्तम् इति चेत् तर्हि तदेव अस्तु प्रधानत्वं किमर्थम् इति प्रधानत्वदलं किमर्थम् प्रश्नः ज्ञातो वा इति चेत् सत्यं कृतिसाध्यत्वं पाके अस्ति पाकस्यापि इष्टत्वं भवति पाकस्य कृत्युद्देश्यत्वं नास्ति चेदपि वस्तुतः इष्टत्वम् अस्ति किल अवान्तर इष्टत्वम् अस्ति इति कश्चित् मन्येत तदर्थं कृतिप्रधानत्वं वक्तव्यम् कृत्युद्देश्यत्वं च कृतिकर्मत्वम् कृतिकर्मत्वं च कृत्या प्राप्तुम् इष्टतमत्वम् इष्टतमं च लोके सुखं वर्तमानस्य दुःखस्य तन्निवृत्तिर्वा सुखम् इष्टतमम् इत्युच्यते वर्तमानदुःखस्य निवृत्तिर्वा इष्टतमम् इत्युच्यते तत्र इष्टसुखादिना पुरुषेण स्वप्रयत्नादृते यदि तदसिद्धिः प्रतीता तत्र प्रयत्नेच्छुः प्रवर्तते पुरुष इति न क्वचिदपि इच्छाविषयस्य कृत्यधीनसिद्धित्वमन्तरेण कृत्युद्देश्यत्वं नाम किञ्चिदपि उपलभ्यते तत्र इष्टसुखादिना पुरुषेण इति पङ्क्तिरस्ति कश्चित् पुरुषः इष्टसुखः ये सुखम् इच्छति सः स्वप्रयत्नादिते इष्टं न भवति इति यदि जानाति तदानीं प्रयत्नेच्छुः पुरुषः प्रवर्तते एवञ्च कृत्यधीनसिद्धित्वम् अन्तरेण कृत्युद्देश्यत्वं नाम किञ्चित् वस्तु नास्त्येव कृत्यधीनसिद्धित्वम् अन्तर तद्विना अन्यत् किञ्चित् कृत्युद्देश्यत्वं नास्त्येव कः अभिप्रायः सुखस्य दुःखनिवृत्तेर्वा कृत्युद्देश्यत्वं भवेत् तदपेक्षया अन्यस्य कस्यचित् पदार्थस्य कृत्युद्देश्यत्वं वक्तुं न शक्यते तदपेक्षया अन्यस्य पदार्थस्य कृत्युद्देश्यत्वं वक्तुं न शक्यते इति अभिप्रायः ज्ञातं वा तत्र इष्टसुखादिना पुरुषेण स्वप्रयत्नादृते यदि सुखस्य दुःखनिवृत्तेर्वा असिद्धिः प्रतीता ततः प्रयत्नेच्छुः प्रवर्तते पुरुष इति न क्वचिदपि इच्छाविषयस्य कृत्यधीनसिद्धित्वम् अन्तरेण कृत्युद्देश्यत्वं नाम किञ्चिदपि उपलभ्यते
ज्ञातं वा? प्रत्युद्देशत्वस्य लक्षणं किञ्चित् उक्तं किल पूर्वं तद्वे सति इत्यादिकम् उक्तं किल एवं तल्लक्षणं मास्तु सत्यं तल्लक्षणं प्राभाकरोक्तं लक्षणं तस्य विवरणं तावत् श्रुतप्रकाशिकाचार्येण कृतं भगवता तु विविच्य एवमेव वक्तव्यं तदपेक्षया अन्यद् नास्ति तर्हि कुत्र भवदभिमतस्य कार्यस्य अपूर्वस्य प्रशस्तिः इति पृच्छते ज्ञातं वा इच्छाविषयस्य प्रेरकत्वञ्च प्रयत्नाधीनसिद्धित्वमेव तथैव प्रवृत्तेः तत्र पूर्वपक्षिणा उक्तमस्ति आत्मसिद्ध्यनुकूलस्य नियोज्यस्य प्रसिद्धये कुर्वत् स्वर्गादिकमपि प्रधानं कार्यमेव नः इति आत्मसिद्धि अनुकूलस्य नियोज्यस्य प्रसिद्धये कश्चित् नियोज्यः प्रसिद्धः न भवति चेत् अपूर्वमेव प्रसिद्धं न भवति कार्यमेव प्रसिद्धं न भवति अस्य कार्यत्वं कदा भवति कश्चित् करोति चेदेव कस्यचित् आचार्यत्वं कथं भवति कश्चित् शिष्यः लभ्यते चेदेव अस्य कार्यत्वं कदा भवति नियोज्यः कश्चित् लभ्यते चेदेव आत्मसिद्ध्यनुकूलस्य नियोज्यस्य प्रसिद्धये कुर्वत् स्वर्गादिकमपि तदर्थं किं करोति नियोज्यः कश्चित् अपेक्षितः नियोज्यः कः यः स्वकीयत्वेन कार्यं बुध्यते इदं मम कार्यम् इति यः बुध्यते सः पुरुषः नियोज्यः तादृशपुरुषः कथं सिद्ध्येत् किञ्चित् स्वर्गादिकं प्रदर्श्यते चेत् सिद्ध्यति अतः किं करोति अपूर्वं कार्यं स्वस्य कार्यत्वसिद्धये नियोज्यम् अपेक्षते नियोज्यं कदा लभ्यते किञ्चित् फलं प्रदर्श्यते चेदेव भो अहं स्वर्गं करिष्यामि इति चेत् इदं मम कार्यम् इति सः बुध्यते तेषां पङ्क्तिः तेषां वाक्यम् अतः सुखव्यतिरिक्तस्य क्रियादेः अनुकूलत्वं न सम्भवति तत्र इच्छाविषयस्य प्रेरकत्वञ्च पङ्क्ति मया अन्यथा पठिता पुनः पठामि इच्छाविषयस्य प्रेरकत्वञ्च प्रयत्नाधीनसिद्धित्वमेव इच्छाविषयस्य प्रेरकत्वम् इच्छाविषयः भवति अपूर्वम् इष्टम् अपूर्वस्य प्रेरकत्वं भवति अपूर्वे यत् प्रेरकत्वम् अस्ति तदेव अपूर्वस्य कार्यत्वं येन प्रेरितः पुरुषः कार्यं करोति तद्भवति कार्यं येन प्रेरितः पुरुषः प्रयतते तदेव कार्यम् एवञ्च अपूर्वेण प्रेरितः जनः प्रवर्तते इति कृत्वा अपूर्वं कार्यम् इच्छाविषयस्य प्रेरकत्वञ्च प्रयत्नाधीनसिद्धित्वमेव तदेव प्रवृत्तेः प्रयत्नाधीनसिद्धित्वमेव प्रेरकत्वम् इत्युक्तौ तत्र वदति प्रेरकत्वं नाम प्रयत्नाधीनसिद्धित्वमेव इच्छाविषयस्य इष्टस्य प्रेरकत्वं प्रयत्नाधीनसिद्धित्वं तदेव प्रवृत्तिर्भवति तच्च किम् इष्टमेव स्वर्गादिकमेव भवदभिमतं कार्यं किमस्ति भवदभिमतं कार्यं किमपि नास्ति तत्र सुखं दुःखनिवृत्तिर्वा प्रयत्नाधीनसिद्धिकं तथैव प्रवृत्तिर्भवति इति कृत्वा तदपेक्षया अन्यत् कार्यं नास्ति पुरुषानुकूलत्वं कृत्युद्देश्यत्वं नाम पुरुषानुकूलत्वम् इत्युक्तम् अत्र कश्चित् प्रश्नः पुरुषानुकूलत्वं कृत्युद्देश्यत्वम् इति शब्दस्य कोऽर्थः कथम् अर्थः कृत्युद्देश्यत्वम् इति अस्ति तत्र निर्वचनं क्रियते चेत् पुरुषानुकूलत्वम् इति अर्थः कथं भवति इति चेत् तत्र आर्थिकः अर्थः प्राभाकरेण उच्यते यतः सुखमेव पुरुषानुकूलं
न च दुःखनिवृत्ते पुरुषानुकूलत्वं दुःखनिवृत्तिरपि पुरुषानुकूला नास्ति इति उच्यते। कुत इति चेत् पुरुषानुकूलं सुखं पुरुषप्रतिकूलं दुःखं। न्यायताम् अनुकूलतया वेदनीयं सुखमिति नैयायिकभाषा। अस्माकं भाषा पुरुषानुकूलं सुखं पुरुषप्रतिकूलं दुःखम् इत्येव स्वरूपविवेकः। दुःखस्य प्रतिकूलतया तन्निवृत्तिरिष्टा भवति। पुरुष अनुकूलत्वं दुःखनिवृत्तेर्नास्ति। दुःखं प्रतिकूलम् इति कृत्वा तन्निवृत्तिम् इच्छति। पुरुष अनुकूलत्वं तु सुखे एव। अनुकूलप्रतिकूलान्वय विरहे स्वरूपेण अवस्थितिः दुःखनिवृत्तिः। दुःखनिवृत्तिः पुरुषानुकूला नास्ति। दुःखनिवृत्तिः पुरुषानुकूला नास्ति। अनुकूलप्रतिकूलान्वय विरहे स्वरूपेण अवस्थितिः दुःखनिवृत्तिः। अनुकूलत्वपि नास्ति प्रतिकूलत्वपि नास्ति। स्वरूपेण या अवस्थितिः सा दुःखनिवृत्तिरित्युच्यते। अतः सुखव्यतिरिक्तस्य क्रियादेः अनुकूलत्वं न सम्भवति। यागादे अनुकूलत्वं न सम्भवति। क्रियादेः इत्यादिना आदिशब्देन भवदभिमतं किञ्चित् विलक्षणं वस्तु अस्ति किल, तस्यापि न भवति।